मायतनवती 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 माहुति माहुति मायतनवती करोति करोत्यायतनवती माहुति माहुति मायतनवती करोति आहुतिमित्याहुतिम् आयतनवती करोति करोत्यायतनवती मायतनवती करोति यत्कामो यत्कामः करोति मित्यायतनावती करोति यत्कामो यत्कामः करोति करोति यत्काम एनामेनां यत्करोति यत्काम एनां यत्कामो यत्काम एनां जहोति जहोत्येनां यत्कामो यत्काम एनां जहोति यत्काम इति यत् कामः एनां जहोति जहोत्येनामेनां त्येनामेनां जहोति तत् जहोति तत्तज्जहोति जहोति तदेना वैव तत्तदेवा वा वैव तत्तदेवा वा वरुन्धे रुन्धे वैवैवावरुन्धे अवरुन्धे रुन्धे वावरुन्धे रुद्रो रुद्रो रुन्धे वावरुन्धे रुद्रः रुद्रो रुद्रो रुन्धे रुन्धे रुद्रो वै रुद्रो रुन्धे रुन्धे रुद्रो वै रुद्रो रुद्रो वा एष एष वै रुद्रो रुद्रो वा एषः एष एषमैव एष यद्यदेषमैव एष यद् एष यद्यदेष एष यदग्निरग्निर्यदेष एष यदग्निः यद्यदग्निस्तस्य तस्याग्निर्यद्यदग्निस्तस्य तस्याग्निरग्निस्तस्यैते एते तस्याग्निरग्निस्तस्यैते एते तस्य तस्यैते तनुवौ तनुभावेते तस्य तस्यैते तनुवौ एते तनुवौ तनुभावेते एते तनुवौ घोरा घोरा तनुभावेते एते तनुवौ घोरा एते इत्येते तनुवौ घोरा घोरा तनुवौ घोरान्यान्या घोरा तनुवौ घोरान्या घोरान्यान्या घोरा घोरान्या शिवा शिवान्या घोरा घोरान्या शिवा अन्या शिवा शिवान्यान्या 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 शिवान्या शिवान्यान्या शिवा शिवान्या यद्यदन्या शिवा शिवान्या यत् अन्या यद्यदन्यान्या यच्छतरुद्रेय कोशतरुद्रेय यदन्यान्या यच्छतरुद्रेयम् यच्छतरुद्रेय घोषतरुद्रेय यद्यच्छतरुद्रेयं जहोति जहोति शतरुद्रेय यद्यच्छतरुद्रेयं जहोति शतरुद्रेयं जहोति जहोति शतरुद्रेय कोशतरुद्रेयं जहोति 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 शतरुद्रेय कोशतरुद्रेयं जहोति या शतरुद्रेयमिति शता रुद्रेयं जहोति या जहोति जहोति यैवैव या जहोति जहोति यैव यैवैव या यैवास्यास्यैव या यैवास्या एवास्यास्यैवैवास्य घोरा घोरास्यैवैवास्य घोरा घोरा घोरास्यास्य घोरा तनोस्तनोर्घोरास्यास्य घोरा तनोः घोरा तनोस्तनोर्घोरा घोरा तनोस्तां तां तनोर्घोरा घोरा तनोस्तान्तेन तेन तां तनोस्तनोस्तान्तेन तेन तां तेन शमयति शमयति तेन तां तेन शमयति शमयति तेन तेन शमयति यद्यच्छमयति तेन तेन शमयति यद्वसोद्धारां धारां वसोद्धारां धारां वसोर्वसोर्धारां जहोति जहोति धारां वसोर्वसोर्धारां जहोति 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 धारां जहोति या जहोति धारां जहोति या जहोति जहोति यैवैव या जहोति जहोति यैव यैवास्यास्यैव या यैवास्या एवास्यास्यैवैवास्य घोरास्यैवैवास्य शिवा शिवास्यास्य शिवा तनोस्तनो शिवास्यास्य शिवा तनो
तनुः शिव शिव तनुस्तां तां तनुः शिव शिव तनुस्तां